ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుప్యో నమ మాత్రే నమ శ్రీ యంత్రోద్ధారక హనుమాన్ స్తోత్రం ఈ స్తోత్రము ఎంతో మహిమ కలది భక్తితో ఈ స్తోత్రాన్ని మూడు వారాల పాటు పఠించిన లేదా విన్న అన్ని కోరికలు తీరుతాయి సంతానం యశస్సు కలుగుతుంది విద్యార్థులకు విద్య లభిస్తుంది ధనార్థులకు ధనం లభిస్తుంది సర్వ పాపాలు హరించబడతాయి అని కూడా పెద్దలు చెప్తున్నారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ యంత్రోధారక హనుమాన్ స్తోత్రం నమోమి రామశసు చసురుద్రుమం श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निहं पीनवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमं देवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितम् त्रिंशत्कोटिबीजसंयुक्तं द्वादशावर्तिप्रतिष्ठितं पद्मासनस्थितं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयंकरं हस्तौ हृदिस्थो सुकृताञ्जलिम् हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येण सर्वदुर्मतभञ्जकम् सर्वदाभीष्टदातारं सतां वैदृढमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषण तत्परम् अक्षादिप्राणहन्तारं लङ्कादहन लक्ष्मणप्राणदातारं सर्ववानरयूधपं किङ्कराः सर्वदेवाद्याः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्तगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन ना परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं रूपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः लभते भिष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वधा मास्तु सन्देहो हरिः साक्षिजगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोधारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते इति श्रीव्यासराजकृतयन्त्रोद्धारकहनुमस्तोत्रं यदक्षरपदभ्रष्टं मात्रा हीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवानारायणं नमोऽस्तु ते सर्वं श्रीकृष्णार्पणमस्ते